स्वात्मस्थितः सर्वगतः समस्तव्यापारवेदी विनिवृत्तसङ्गः प्रवृद्धकालोऽप्यजरो वरेण्यः पायात् पुरुषः पुराणः परैरचिन्त्यं युगभारमेक स्तोतुं वहन्योगिभिरप्यशक्यः स्तुत्योद्यमेऽसौ वृषभो न भानो किमप्रवेशे विशति प्रदीपः तत्याज शक्रः शकनाभिमानं नाहन्त्यजामि स्तवनानुबन्धं स्वल्पेन बोधेन ततोऽधिकार्थ वातायनेनैव निरूपयामि त्वं विश्वदृष्ट्वा सकलैरदृश्यो विद्वानशेषं निखिलैरवेद्यः वक्तुं कियान् कीदृश इत्यशक्यः स्ततिस्ततो शक्तिकथात्वास्तु व्यापीडितं बालमिवात्मदोषैरुल्लाघतां लोकमवापिपस्त्वं हिताहितान्वेषणमान्यभाज सर्वस्य जन्तोरसि बालवैद्यः दातान् हर्ता दिवसं विवस्वा नद्यश्वैत्यच्युत दर्शिताशः सव्याजमेवं गमयत्यशक्तः क्षणेन दत्सेऽभिमतं नताय उपैति भक्त्या सुमुखसुखानि त्वयि स्वभावाद्विमुखश्च दुःखं सदा वदातद्युतिरेकरूपस्तयोस्त्वमादर्शैवावभासि अगाधताभ्येसयत पयोधि मेरोश्च तुङ्गा प्रकृतिसयत्र द्यावा पृथ्व्यो पृथुता तथैव व्यापत्वदीया भुवनान्तराणि तवानवस्था परमार्थतत्त्वं त्वया न गीता पुनरागमश्च दृष्टं विहाय त्वमदृष्टिमैषि विरुद्धवृत्तोऽपि समञ्जसस्त्वं स्मरसुदग्धो भवतैव तस्मिन् उद्धूलितात्मा यदि नाम शम्भुः अशेतवृन्दोपहतोऽपि विष्णुः किं गृह्यते येन भवान् जागः स नीरजः स्यादपरो घवान् वा तद्दोषकीत्यैव न ते गुणित्वम् स्वतोऽम्बुराशेर्महिमानदेव स्तोकापवादेन जलाशयस्य कर्मस्थितिं जन्तुरनेकभूमि नयत्यमुंसा च परस्परस्य त्वन्नेतुभावं हितयोर्भवाब्धो जिनेन्द्रनौ नाविकयोरिवाख्यः सुखाय दुःखानि गुणाय दोषान् धर्माय पापानि समाचरन्ति तैलाय बाला सिकता
समूहनिपीडयन्ति स्फुटमत्वदीया विशापहारं मणिमौषधानि मन्त्रं समुद्दिश्य रसायनं च भ्राम्यन्त्यहो न त्वमिति स्मरन्ति पर्यायनामानि तवैव तानि चित्तेन किञ्चित् कृतवानसि त्वं देवः कृतश्चेतसि येन सर्वं हस्ते कृतं तेन जगद्विचित्रं सुखेन जीवत्यपि चित्तबाह्यः त्रिकालतत्त्वं त्वमवैस्त्रिलोकी स्वामीति संख्यानीयतेरमीषाम् बोधाधिपत्यं प्रति न भविष्यं स्तेनेऽपि चेद्व्याप्स्यदमुनपीदम् नाकस्य पत्युः परिकर्मरम्यं नागम्य रूपस्य तवुपकारी तस्यैव हेतुः स्वसुखस्य भानो रुबिभ्रतच्छत्रमिवादरेण कोपेक्षकस्त्वं क्व सुखोपदेशः स चेत् किमिच्छा प्रतिकूलवादः क्वासौ क्व वा सर्वजगत्प्रियत्वं तन्नो यथा तथ्यमवेविचन्ते तुङ्गात् फलं यत्तदकिञ्चनाच्च प्राप्यं समृद्धान् धनेश्वरादे निरम्भसोकृच्च तमादिवाद्रे नैकापि निर्यातिधुनि पयोधे त्रयोक्यसेवानियमाय दण्डं दध्रे यतीन्द्रोलिनयेन तस्य तत्प्रातिहार्यं भवतः कुतस्त्यं तत्कर्मयोगाद्यधि वातवास्तु श्रिया परं पश्यति साधुनिस्वः श्रीमान् न कश्चित् कृपणं त्वदन्यः यथा प्रकाशस्थितमन्धकारस्थायीक्षते सौन तथा तमस्थम् स्ववृद्धिनिश्वासनिमेषभाजि प्रत्यक्षमात्मानुभवेऽपि मूढः किञ्चाखिलगेयविवर्ति बोधस्वरूपमध्यक्षमवैति लोकः तस्यात्मजस्तस्य पितेति देव त्वामेव गायन्ति कुलं प्रकाश्य तेऽद्यापि नन्वाश्मनमित्यवश्यं पाणौ कृतं हेम पुनस्त्यजन्ति दत्तस्त्रिलोक्यां पटहोऽभिभूता सुरासुरास्तस्य महान् सलाभः मोहस्य मोहस्त्वयिको विरोधः मलस्य नाशो बलवद्विरोधः मार्गस्वयैको ददृशे विमुक्तेश्चतुर्गतीनां गहनं परेण सर्वं मया दृष्टमिति स्मयेन त्वं मा कदाचित् भुजमालुलोक स्वर्भानुरर्कस्य हविर्भुजोऽम्भ कल्पान्तवातोऽम्बुनिधेर्विघात संसारभोगस्य वियोगभावो विपक्षपूर्वाभ्युदयास्त्वदन्ये अजानतस्त्वां न मत फलं यत्तज्जानतोऽन्यं न तु देवतेति हरिं मणिका च धिया दधानस्तन्तस्य बुद्ध्या
न रिक्ता प्रशस्तवाचश्च पुराकषाये दग्धस्य देव व्यवहारमाहुः कतस्य दीपस्य हि नन्दितत्वं कृष्टं कपालस्य च मङ्गलत्वम् नानार्थमेकार्थमदस्त्वदुक्तं हितं वचस्ते निशमय्यवप्तुः निर्दोषतां केन विभावयन्ति ज्वरेण मुक्ता सुगमा स्वरेण न क्वापि वाञ्छा भवति च वाक्ते काले क्वचित् कोऽपि तथा नियोगः न पूरयाम्यं बुद्धिमित्युतं स्वयं हि शीतद्युतिरभ्युदेति। गणागभीरा परमाः प्रसन्ना बहुप्रकारा बहवस्तवेति दृष्टोऽयमन्तस्तवनेन तेषां गुणो गुणानां किमतः परोऽस्ति स्तत्यां परं नाभिमतं हि भक्त्या स्मृत्या प्रणत्या च ततो भजामि स्मरामि देवं प्रणमामि नित्यं केनाप्युपायेन फलं हि साध्यम् ततस्त्रिलोकीनगराधिदेवं नित्यं परं ज्योतिरनन्तशक्तिम् अपुण्यपापं परपुण्यहेतुं नमाम्यहं वन्द्यमवन्दितारम् अशब्दमस्पर्शमरूपगन्धं त्वानीरसं तद्विषयावबोधं सर्वस्य मातारममेयमन्यैर्जिनेन्द्रमस्मार्यमनुस्मरामि अगाधमन्यैर्मनसाप्यलयं निष्किञ्चनं प्रार्थितमर्थवद्भिः विश्वस्य पारं तमदृष्टपारं पतिं जिनानां शरणं व्रजामि त्रैलोक्यदीक्षा गुरवे नमस्ते यो वर्धमानोऽपि निजोन्नतो भूत् प्रागण्डशैल पुनरत्रिकल्पः पश्चान्न मेरुकुलपर्वतो भूत् स्वयं प्रकाशस्य दिवानिशा वा न बाध्यता यस्य न बाधकत्वं न लाघवं गौरवमेकरूपं वन्दे विभुकालकलामतीतम् इति स्तुतिं देवविधाय दैन्या ध्वरं न याचे त्वमुपेक्षकोऽसि छायाकलं संशयत स्वतः स्यात् कश्चायया याचितयात्मलाभः अथास्ते दित्साय दिवोपरोध त्रयेव सक्तां दिशभक्तिबुद्धिं करिष्यते नैव तथा कृपां मे को वात्मपोषे सुमुखो न सूरिः वितरितविहिता यथा कथञ्चित् जिनविनताय मनीषिता निभक्ति त्वयि नुति विषय पुनर्विशेषा दिशति सुखानि यशो